नमो नमः। संस्कृतभारती दूरस्थ शिक्षण विभागः। हस्ताक्षरलेखनाभिमानः। द्वितीयः मासः। अपश्चिमः पश्चिमे इत्यस्मात् पुस्तकात्। समरसता संस्कृतेन इति लेखात् एकं पुटम्। सनिवेल् हिन्दुदेवालये यदा कक्ष्या प्राचलत् तदा तेषु एव दिनेषु सायङ्काले क्युपर्टिनोनगरे अपरा अपि कक्ष्या प्राचलत्। तत्र प्रायः 40 जनाः भागं गृहीतवन्तः। उत्साहिनां युवतियुवकानां गणः आसीत् सः। तेषु बहवः सङ्गणक अभियन्तारः एव। सङ्गणके उपयोगाय अतीव उत्तमा भाषा संस्कृतम् इत्येतत् बहूनां कुतूहलकारकः विषयः अस्ति इत्यतः सङ्गणक अभियन्तारः विशेषतया संस्कृतविषये आकृष्टाः सन्ति। स्यान्फ्रान्सिस्को नगरे तत्समीपस्थयोः नगरयोः प्रवृत्तं शिबिरद्वयम् अपि अतीव समीचीनम् आसीत्। तेषु सर्वेषु दिनेषु गणपतिशिवरामाभ्यां सह एव आसीत् मम वासः। तौ च ब्रह्मचारिणौ स्वयंपाकस्य नानाविधान् प्रयोगान् कुर्वन्तौ माम् अपि भोजयतः स्म। प्रसन्नगणपतिः तु मध्ये मध्ये विश्वासमहोदय, भोजनार्थं भवते परह्यस्तनम् ओदनं परिवेशयानि उत ह्यस्तनम् इति वदन् परिहासं करोति स्म। अद्यतनं तु ओदनं नास्ति एव। ब्रह्मचारिणां पाकविधानम् एव एतत्। सकृत् कृतं चेत् पुनः 3-4 दिनानि यावत् तद्विषये चिन्तनीयम् एव नास्ति। उत्तमं दधि तक्रादिकं च अतीव न्यूनमूल्येन लभ्यते। अतः भोजनम् इत्येतत् कदापि न समस्यायै। अविवाहितानामपि। नागराजपाटीलः मूलतः उत्तरकर्णाटकीयः। यदा सः बेङ्गलूरुनगरे भारतीयविज्ञानमन्दिरे छात्रः आसीत् तदा एव तत्रत्ये संस्कृतसङ्घे सक्रियः कार्यकर्ता आसीत्। वीथीनाटकादिषु अभिनयं करोति स्म। इदानीं तु अत्रत्यायां कस्याञ्चित् संस्थायां सङ्गणक अभियन्ता अस्ति। पत्नी रेखा पाटील्, पुत्री प्रियाङ्का, पुत्रश्च शशाङ्कः। एतैः उपेतः लघुः परिवारः तस्य। साहित्यसङ्गीतादिषु कलासु आसक्तः सः हिन्दुस्थानीगायकः अपि। IDRF संस्थायाः उपाध्यक्षः सन् सः अनेकविधेषु सामाजिककार्येषु व्यापृतः अस्ति। एकस्मिन् दिने नागराजपाटीलः मां स्यान्फ्रान्सिस्को नगरवीक्षणार्थं नीतवान्। नगरस्य अत्याकर्षकं स्थानं गोल्डन् गेट् नामकः सेतुः दृष्टः। 65 वर्षेभ्यः पूर्वं निर्मितः एषः सेतुः 2 एव स्तम्भयोः आधारेण स्थितः अस्ति। युगपत् षण्णां वाहनानां गमनाय यावत् आवश्यकं तावत् वैशाल्यम् अस्ति अस्य सेतोः। सम्पूर्णतया नारङ्गवर्णेन लिप्तः एषः सेतुः हिमावृतः चेदपि दूरादेव द्रष्टुं शक्यः। स्यान्फ्रान्सिस्को नगरस्य उत्तरतीरं मेरिन् कैण्ट् इत्यनेन प्रदेशेन संयोजयतः एतस्य लम्बमानस्य सेतोः पार्श्वे समुद्रोत्पन्नानां विक्रयणार्थं विपणिः एव अस्ति। नानाविधस्य मनोरञ्जनस्य अपि अत्र अवसरः अस्ति। नमो नमः। एतेषां सर्वेषां सुन्दरं हस्ताक्षरं दृष्टम्। भवन्तः अपि हस्तेन सुन्दरं लिखित्वा प्रेषयन्तु। विवरणानि अत्र एव सन्ति। नमो नमः।